सर्भ्यन्त स एव जाता शनैष्यमाणं सत्यं नयनादे सति सर्वतो मुखः। ओम अग्निपञ्चाक्षरमन्त्रस्य ध्रुवतगोशिकरुषे ब्रह्मा विष्णु महेश्वरदेव धावं शक्ति दधीचिवत्रः भूतकल्प्रवर वैदिकनामाग्न्यासनं नमः। दधीचिवत्र भूतकुल वैदिकनामाग्नि पादासनं सुरापद्ये नमः। दधीचिवत्रः भूतकल्प्रवर वैदिकनामाग्नि स्वागं हेयङ्गणमार्थे ॐ प्रजापते स्वाहा। इदं प्रजापते पूर्वाहारः। ॐ इन्द्राय स्वाहा। इदमिन्द्राय दक्षिणाहारः। ॐ अग्नये स्वाहा। इदमग्नये पश्चिमाहारः। ॐ समाय स्वाहा। इदं समाय उत्तराहार। ॐ अन्तरिक्षाय स्वाहा। इदमन्तरिक्षाय मध्ये अक्षधरं षष्ठी श्री विष्णु पुण्याहं पुण्यं पुण्यं उचतं गो ब्राह्मणभ्यो गो ब्राह्मणभ्यो राज्य प्रदान।